कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ तृतीयोऽध्यायः। श्रीशुक उवाच। अथ सर्वगुणोपेतः कालः परमशोभनः यर्हेवाजनजन्मक्षं सान्त्रक्षग्रहतारकं दिशप्रसेदुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठ पुरग्रामव्रजाकरा नद्यप्रसन्नसलिला हृदा जलरुहश्रियः द्विजालीकुलसन्नादस्तव कावनराजयः ववौ वायुसुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्धत मनास्यासन् प्रसन्नानि साधूनामसुरद्रुहां जायमाने जने तस्मिन् नेदुर्दुन्दुभयो दिवि जगुकिन्नरगन्धर्वास्तुष्टुवो सिद्धचारणाः विद्याधैर्यस्य ननुतुरप्सरोभिः समं तदा मुमुचुर्मुनयो देवा सोमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगर्जुरनुसागरं निशीते तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद्यथा प्राच्यां दिशिन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदायुधायुधं शिवसलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोधसौभगं महार्हवैदूर्यकिरीटकुण्डल त्विषा परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्चन्दकङ्कणादिभिः विरोचमानं वसुदेव ईक्षत सविस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोऽस्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनमस्तौ तवधार्य पूरुषं परं नताङ्गः कृतधिकृताञ्जलिः स्वरोचिषा भारतसूतिकाग्रहं विरोचयन्तं गतभिप्रभाववेत् वसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषप्रकृते परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदिक् स एव स्वप्रकृत्येदं स्वस्वाग्रेत गुणात्मकं तदनु त्वं प्रविष्ट इव भाव्यसे यथेमे विकृता भावास्तथा ते विकृतैः सह नानावीर्या पृथग्भूता विराजं जनयन्ति सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगता इव प्रागेव विद्यमानत्वान्न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैः ग्राह्यै गुणैः सन्नपि तद्गुणाग्रह अनावृतत्वाद्बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः यात्मनो दृश्यगुणेषु सन्निधि व्यवश्यते स्वयव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितं सम्यग् यतस्त्यक्तमुपाददत् पुमान् तत्त्वस्य जन्मस्थितिसंयमान् विभो वदन्त्यनिहादगुणादविक्रियात् त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः सत्वं त्रिलोकस्थितये स्वमायया विवर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरिक्षिषुर्
ग्रहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूथपैर्निर्व्यूहमानानि हनेष्यसे चमुः। अयं त्वसभ्यस्तव जन्मनो ग्रहे श्रुत्वाग्रजांस्ते न्यवधीत्सुरेश्वर सतेऽवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवाभिसरत्युदायुधः। श्रीशुक उवाच अथैनात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता। देवक्योवाच रूपं यत्तत्प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्वं साक्षाद्विष्णुरध्यात्मदीपः। नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः। योऽयं कालस्तस्यते व्यक्तबन्धो चेष्टाम् आहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां स्त्वं त्वेषानं क्षेमधाम प्रपद्ये। मृत्युर्मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्यगच्छत् त्वत्पादाब्जं प्राप्य यदच्छयाद्य स्वस्थशेते मृत्युरस्मादपैति। स त्वं घोरादुग्रसेनात्मजान्नः त्राहि त्रस्तान् भृत्यवित्रासहासि। रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मांशदशां कृशिष्टा। जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवद्येतो कंसादहमधीरदिः। उपसंहर विश्वात्मन् अरोरूपमलौकिकं शङ्खचक्रगदापद्म श्रियाजुष्टं चतुर्भुजं। विश्वं यदेतत् स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्। विवर्तिषोऽयं मम गर्वगोऽभूत् अहो न लोकस्य विडम्बनं हि तत्। श्रीभगवान् उवाच त्वमेव पूर्वसर्गे प्रश्ने स्वायम्भुवे सति तदायं सुतपा नाम प्रजापतिरकल्मषः। युवां वै ब्रह्मणा दृष्टौ प्रजासर्गे यदा ततः संयमेन्द्रियग्रामं ते पाथे परमं तपः। वर्षवाता तपहिम घर्मकालगुणाननु सहमानौ श्वासरोध विनिर्धूतमनोमलौ शीर्णपर्णानिलाहारौ उपशान्तेन चेतसा मत्तकामानभीप्सन्तौ मदाराधनमीहतुः। एवं वां तप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः। तदा वां परितुष्टोऽहम् अमुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः। प्रादुरासं वरदराट् युवयो कामदित्सया व्रियतां वर इत्युक्ते मादृशो वां व्रतश्रुतः। अजुष्टग्रामविषया वनपत्यौ च दम्पती न वव्रार्थेपवर्गं मे मोहितौ मम मायया। गते मय्युवां लब्ध्वा वरं मत्सदशं श्रुतं ग्राम्यान् भोगान् भुञ्जाथां युवां प्राप्तमनोरथौ। अदृष्टवान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुतो वामभवं प्रश्निकर्भ इति श्रुतः। त्रयोर्वां पुनरेवाहम् अदित्यामाशकश्यपात् उपेन्द्र इति विख्यातो वामनत्वा च वामनः। तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषाथवां जातो भूयस्तयोरेव सत्यं मे व्याहृतं सति।
एतद्वां दर्शितं रूपं प्राग्जन्मस्मरणाय मे नान्यथा मद्भवं ज्ञानं मृत्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन चाशकत् चिन्तयन्तौ कृतस्नेहौ यास्येथे मद्गतिं परां। श्रीशुक उवाच इत्युक्त्वा श्रीधरिस्तूष्णीं भगवानात्ममायया पित्रोशं पश्यतो सद्यो बभूव प्राकृतः शिशुः। ततश्च सौरिर्भगवत्प्रणोदितः सुतं समादाय ससूतिकाग्रहात् यदा बहिर्गन्तुमियेष तर्हजा या योगमाया जनिनन्दजायया तया हृतप्रत्यय सर्ववृत्तिषु द्वास्थेषु पौरेष्वपि सायितेष्वथ द्वारस्तु सर्वापि हिता दुरत्यया बृहत्कपाटाय सकीलशङ्खलैः ता कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमो रवेः ववर्षपर्जन्य उपांशुगर्जित शेषोन्वगाद्वारि निवारयन् फणैः मघो निवर्षत्य शकर्यमानुजा गम्भीरतोयो घजवोर्मिफेनिला भयानकावर्तशताकुला नदी मार्गं ददौ सिन्धुरिव श्रियः पतेः नन्दव्रजं सौरिरुपेत्य तत्र तान् गोपान् प्रसुप्तान्नुपलभ्य निद्रया श्रुतं यशोदाशयने निधाय तत् सुताम् उपादाय पुनर्गृहानगात् देवक्या शयनेनश्च वसुदेवोऽथ दारिकां प्रतिमुच्य पदोर्लोहम् आस्ते पूर्ववदाव्रतः यशोदानन्दपत्नी च जातं परममुद्यत न तल्लिङ्गं परिश्रान्ता निद्रयापगतस्मृतिः। जय जय स्वस्ति। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो